आनन्दकन्दाय नमः संविन्नाळाय नमः विकारमयकेसरेभ्यो नमः प्रकृतिदेवतेभ्यो नमः पञ्चाशद्वर्णकर्णिकायै नमः ते विश्वतः सोमवृष्णियं भवावाचस्य सङ्गते वर्णो हकारिशं जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत्प्रणआयोगुं चितारिषतु देवो वत्सविता पुनस्वच्छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः तरन्ति सिन्धवः मादेन सन्तोषधीराय जन्मने स्वादुरिन्द्राय सुहवीदुनामेः बृहस्पतिप्रसूतास्थानो मुञ्चन्त्वगुम्हसः सोमस्त्वा राजामृतेनाभिवस्ता पुरोर्वरीयो वरिवस्ते अस्तु जयन्तध्वामनुमदन्तु देवाः यत्र बाणा सम्पतन्ति कुमाराभिषिखानि वा इन्द्रो नस्तत्र रुद्रः विश्वाः शर्म यच्छतु कवचायमुम् निर्भपत्येकमिर्दय्यावन्तो ब्रूयास्मस्तेभ्यः कमकरं प्रचोदातुं शर्मासि शर्म यजमानस्य शर्म मे यच्छैक एव रुद्रो न द्विचाकशीः यामि शुक्तिरिषन्तहस्ते विवर्षस्तवे शिवां गिरित्रतां कुर्वाहि पुंसि पुरुषं जगत् शिवेन वचसा वागीशाश्चा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत् अर्धवोचदनिमत्ताप्रथमोदयो विशतु सहमानाय निर्व्याधिनः व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे सेनानां पतये नमो नमो निषङ्गिण इषुतिमते तस्कराणां नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टे उभाभ्यां उदके नमो बाहुभ्यां नवदन्नने परिके दन्वनो हेतिरस्मान् पुनक्तु विश्वतः अतो जयिषुरादिपुण्या तेषां सहस्रयोजने वदन्वानि तन्मसि ये प्रथां प्रतिरक्षय ऐलमृदायव्युतः ये तीर्थानि प्रचरन्ति भूतानि सर्वसौम्रयातिनः नमो श्रीलग्रीवाय सहस्राक्षाय निरुषे अतो ये अस्य सत्तामोहं तेभ्यो करं नमः प्रमुञ्चदन्तनस्त्वमुपयोनितो मानो महान्तमुतमानो अर्भकं मानोक्षन्तमुत परजाय च नमो मध्यमाय च वदल्पाय च नमो जगन्याय नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथा विनेक्षेत्राणां पतये नमो नमः सूताय हन्याय पंचभूतो भवतु पंचभूतो हवैनामैषः संवायि पंचभूतगुं नमाशास्ते भूयो हविष्कर्णमाशास्ते दिव्यं धामाशास्ते विश्वं प्रियमाशास्ते जटाटवीगलज्जलप्रवाह पावितस्थले घलेवलम्ब्य लम्बिताम्बुजङ्गतुङ्गमालिकां ढमड्ढमड्ढमड्ढमन्निनादमड्ढमर्वयं चकार चण्डताण्डवं तनोतु नः शिव शिवम् जटाकटाः सम्भ्रम भ्रमन्